प्रिय दोस्तों नमस्कार। आज के समय में हर एक व्यक्ति कर्ज से परेशान है और कर्ज से मुक्ति पाना चाहता है। तो कर्ज से मुक्ति के लिए हनुमान जी का ऋण मोचन मंगल स्तोत्र पढ़ना बेहद ही लाभकारी माना जाता है। ज्योतिष के अनुसार अगर आपकी कुंडली में मंगल दोष है तो यह स्तोत्र मंगलवार को करने से दोष से मुक्ति मिल जाती है। ऋण मोचन मंगल स्तोत्र का पाठ करने के लिए शुक्ल पक्ष की कोई भी शुभ तिथि का चयन करिए। शुभ दिन मंगलवार होना चाहिए। ऋण मोचन मंगल स्तोत्र पाठ करने के दिन में प्रातः काल जल्दी उठकर स्नान आदि करके स्वच्छ वस्त्र को धारण कर लें। इसके बाद घर के पूजा स्थान पर लाल कपड़ा बिछाकर हनुमान जी की प्रतिमा को स्थापित करें। प्रतिमा की विधि विधान से पूजा करके ऋण मोचन मंगल स्तोत्र का पाठ करना शुरू कर देना चाहिए। प्रिय दर्शकों, ऋण मोचन मंगल स्तोत्र का पाठ जो भी मनुष्य करता है उस पर मंगल भगवान खुश होकर उसे धन धान प्रदान करते हैं। वह मनुष्य कुबेर भगवान की तरह धन संपत्ति का स्वामी बन जाता है। इस स्तोत्र का प्रतिदिन पाठ करने वाला व्यक्ति हमेशा युवा रहता है और उसे रोग और कर्ज से मुक्ति मिल जाती है। तो चलिए हम श्री ऋण मोचन मंगल स्तोत्र का पाठ करते हैं। ओम अथ श्री ऋण मोचन मंगल स्तोत्रम। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मंगलं प्रणमाम्यहम्। स्तोत्रमंगारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चस्क्रविष्णुनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मंगलं प्रणमाम्यहम्। स्तोत्रमंगारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्।
अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय
ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्रविष्णुम्नां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्रविष्णुम्नां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा
अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्र विष्णुनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्र विष्णुनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्
विरञ्चस्क्र विष्णुनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं। महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मावरोधकः। लोहितो लोहितांगश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकः महाभान भगवन् भक्तवत्सलः। त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चस्क्र विष्णुनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं। महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मावरोधकः। लोहितो लोहितांगश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। एतानि कूजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकः महाभान भगवन् भक्तवत्सलः। त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चस्क्र विष्णुनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः।
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहितांगश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिकर्तापहर्ता च सर्वकामफलप्रदः एतानि कूजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं भक्तिहरतं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकः महाभान भगवन् भक्तवत्सलः त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृत्युवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चस्क्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिर्श्लोकैर्य स्तोति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा इति श्री ऋणमोचक मंगल स्तोत्रम संपूर्णम्।